तृतीयस्तबकः सशरीरायाश्च साधन। शुभ्रस्मितलेशो मातुर्मरुतां नः अन्तस्तिमिराणामन्तं विदधातु। आद्यो भुवनानां माता पितरौ यो देवासुरमत्यैर्वन्द्यावनिनिन्द्यो ब्रूते पृथगेकस्तौ विग्रहवन्तौ आहैकशरीरं द्वन्द्वं कविरन्यः शक्तिं तनुशून्यामीशं च पुमांसं भक्तिप्रमदायां सन्देहयुतोऽन्यः ईशं च तमेके सन्मात्रमुशन्ति ब्रह्मैकमथान्ये गायन्ति न शक्तिं केचित्तनुहीनं प्रज्ञायुतमीशं शक्तिं विदुरस्य प्रज्ञामविकुण्ठाम् उक्तं दधतस्तैः केचित् पुनराहुः मायातनुबन्धं नातस्य सशक्तेः नित्यं सशरीरौ येषां पितरौ तौ एकोऽप्यथवात प्रत्याहनिसर्गः माता पितरौ यत्तावेकशरीरौ चित्रप्रथनाथा सा काचन लीला सन्मात्रकथानां कार्ये मनुजादौ हि स्वान्तविकासः कारणहीनः अद्वैतिभिरन्या मायाश्रयणीया शक्तेरतिरिक्ता सा किमु वादैः न स्यात् पृथगात्मा शक्तेः किमुपाधेः चक्षुष्मितचित्ते विश्वाकृतिता वा एकान्तविधेयौ तौ चेदति सूक्ष्मौ लीलातनुबन्धा शक्तावबिधेयौ भक्ताननुगृह्णद्दिव्याद्भुतलीलः तद्विग्रहबन्धो बोध्योऽलसदर्थः स्त्रीत्वं यदि नेष्टं पुंस्त्वं कुत इष्टं नावा किमु नारी न स्यादनुमेया तस्मात् पितरौ तौ वाच्यौ मतिमन्तौ सौक्ष्मावपि भूयो लीलातनुमन्तौ नास्मत्तनुवत्ते शक्तीश्वरमूर्ति एकामृतरूपा त्वन्या प्रणवात्मा दिव्यं घनतेजः पूर्वध्वनिमन्तः सम्पश्यदशेषं मूर्तिः प्रणवात्मा दिव्यो घनसोमस्यन्दग्नसमन्तः भुञ्जन् भुवनौघं पीयूषशरीरं बोधो नवलम्बो दिव्यं खलु तेजः मोदः परिशुद्धो दिव्यः खलु सोमः सोमांशमहुंशौ यातो घनभावं पित्रोर्भुवनानां सङ्कल्पमहिम्ना आराधयसीशं तं चिन्मयकायम् आनन्दमयाङ्गीतं देवि किलेयं दिव्यं तव कायं दिव्ये तव वस्त्रे दिव्यानि तवाम्बा स्वर्णाभरणानि यद्देवि विलोक्यास्यप्राकृतकाया युक्तिः समतीता सेयं तव माया नव्यास्तनुमध्याः प्रत्नां तनुमध्यां विद्वत्सदसीमा सम्यक् प्रथयन्तु इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनो गणपतिमुनेः कृतौ मासहस्रे तृतीयस्तबकः।